श्रीगुरुभ्यो नमः। सर्वेभ्यः प्रणामः। दिनमिदं नवरात्रस्य प्रथमं दिनम्। अद्य देव्याः स्वरूपं भवति शैलपुत्री इति। एवं योगनिद्रा इत्यपि देव्याः अपरं स्वरूपं स्तूयते। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। श्रीमात्रे नमः। सर्वेभ्यः स्वागतम्। नवसु दिनेषु एकैकं विशिष्टं स्वरूपं देवी दुर्गा धरति। अद्य शैलपुत्री इति नाम्ना सा स्वरूपं धृत्वा सर्वान् अस्मान् अनुगृह्णाति इति विशेषः। देव्याः पार्वत्याः पूर्वतनं जन्म प्रजापतेः दक्षस्य गृहे सम्भवति। दक्षस्य पुत्री दाक्षायिणी इति नाम्ना सा शिवस्य पत्नी बभूव। केनचित् कारणेन दक्षस्तु शिवस्य विषये स्वस्य क्रोधं रक्षति। तस्य क्रोधस्य उपशमनार्थमेव दीर्घमेकं यागसत्रम् आरचयति। तस्मिन् यागसत्रे शिवम् अन्तरेण अन्यान् सर्वानपि देवान् आमन्त्रयति। एवमेव तस्य आमन्त्रणं पुररीकृत्य सर्वेपि देवाः तद्यागस्थानं गमिष्यन्ति। गच्छतः देवान् सर्वान् अवलोक्य सती विषयम् इमं ज्ञास्यति। ज्ञात्वा च स्वस्य गृहे जायमाने कार्यक्रमे स्वमपि भागिनी भवेयम् इति चिन्तयति। एवं चिन्तयित्वा शिवस्य अनुमतिं प्रार्थयते। परन्तु अनामन्त्रिते स्थाने गमनम् अनुचितम् इति ज्ञापयन् परशिवः तस्य निराकरणं करोति। तथापि सतीदेव्याः निरन्तरम् अनुमतिप्रार्थनेन भद्रताङ्गीकारपूर्वकं तां नन्द्यादिभिः गणैः सह प्रेषयति। नन्द्यादिभिः सह देवी सती दक्षस्य यागस्थानं गच्छति। परन्तु पिता दक्षः पुत्रीमपि आदरं विनैव पश्यति। यागे च तस्मिन् सर्वेभ्यः देवेभ्यः आद्यादिप्रदानं करोति दक्षः। परन्तु हविःप्रदानकालेऽपि शिवमन्तरेण अन्येभ्यः केवलम् आद्यदानं करिष्यति। इदमवलोक्य यदा सती दक्षस्य सविधे पृच्छति तदानीं दक्षः शिवस्य अपमाननं सर्वेषां पुरतः करोति। सर्वेषां सम्मुखे स्वभर्तुः अपमाननं सोढुम् अशक्ता देवी सती योगाग्नौ स्वशरीरं स्थापयति। एवम् अनुचिते प्रसङ्गे सञ्जाते विचारः शिवं प्राप्नोति। क्रुद्धश्च परमेश्वरः स्वस्य क्रोधमूर्तिं वीरभद्रं तत्र प्रेषयति। यागस्थानं समागतः वीरभद्रः दक्षसहिततया समग्रं यागस्थानं नाशयित्वा दक्षं कठोरतया दण्डयति। ततश्च परमेश्वरः दग्धं सतीदेहं स्वकरयोः गृहीत्वा सर्वेषु लोकेषु सञ्चरति। एवं सञ्चरमाणे शिवे विष्णुः शिवस्य क्रोधं शमयितुं स्वायुधं सुदर्शनं त्यजति। सुदर्शनचक्रं देव्याः शरीरम् अनेकधा खण्डशः विभजते। तान्येव अङ्गानि भूमौ अनेकेषु स्थानेषु पतितानि शक्तिपीठम् इति नाम्ना अद्यापि प्रसिद्धानि। सर्वत्र देव्याः विशेष उपासनं वयं द्रष्टुं शक्नुमः। ततश्च परशिवः हिमालयं समागत्य तपसि लीनो भवति। समाने काले अन्यत्र पर्वतश्रेष्ठस्य हिमालयस्य पुत्रीत्वेन सतीदेवी जन्म प्राप्नोति। तादृशी शैलस्य पुत्री शैलपुत्री इति नाम्ना अद्य स्वरूपम् आधृत्य अस्मान् सर्वान् अनुगृह्णाति। तां वयं सर्वेपि आराधयामः इति निवेदनम्। एवमेव अन्यत् स्वरूपं योगनिद्रा इति। पुराकाले यदा प्रलयकालः सन्निहितः तदानीं समग्रः अपि प्रपञ्चः जलावृतः जातः। जलमये सकलस्थाने विष्णुः भगवान् जगद्रक्षकः स्वस्य आसने शेषनागे शयनं करोति।
यदा सः योगनिद्रां गतः तदानीं विष्णोः कर्णमलात् मधुकैटभौ इति नामानौ द्वौ असुरौ समुत्पन्नौ। तौ च विष्णोः नाभिकमले विद्यमानं ब्रह्माण्डं परिवीक्ष्य तस्य संहारं कर्तुं प्रयत्नं कृतवन्तौ। तदानीं ब्रह्मा, यः हिरण्यगर्भः, सः स्वस्य रक्षणार्थं जगद्रक्षणार्थं च देवीं योगनिद्रां प्रार्थयते। तदानीं योगनिद्रास्वरूपेण देवी प्रत्यक्षा भवति। सा किं करिष्यति इति पश्यामः अग्रिमे चित्रे। पुनर्मिलामः। धन्यवादः।